नमस्ते उपविश सर्वे कुशलं वा? आं माताजी। छात्रा अद्य वयं स्वदेशी आहारम् इति पाठं पठामः। आं माताजी। माताजी, स्वदेशी आहारं नाम किम्? उपविश स्वनाम किम्? माताजी, स्वनाम मम। न माताजी, स्वनाम अस्माकम्। उत्तमम्। उपविश देशी नाम किम्? माताजी, देशी नाम कंट्री। उत्तमम्। उपविश इदानीं किं वदन्तु? स्वदेशी माताजी। उत्तमम्। आहार नाम किम्? आहार नाम भोजनं माताजी। उत्तमम्। इदानीं मिलित्वा वदन्तु। स्वदेशी भोजनं माताजी। सत्यं। स्वदेशी भोजनं नाम अस्माकं देशस्य आहारः इति अर्थः। अत्र नानाविधखाद्यानि सन्ति भारतदेशे। आगच्छन्तु वयम् एकत्र गमिष्यामः। आं माताजी, गमिष्यामः। एतत् गृहं वा उपाहारमन्दिरं वा? किमर्थमेवं पृच्छति भोः? एतत् अविभक्तकुटुम्बम् अस्ति। सर्वे मिलित्वा वासं कुर्वन्ति। आगच्छन्तु। नमस्ते, कः विशेषः? पश्यन्तु छात्र, एषः ज्येष्ठः। एतस्य वयः कति जानन्ति वा? 50 भवेत्। नहीं रे, 60 भवेत्। नहीं 80 भवेत्। सर्वदा नहीं, एषः 125 वयः अस्ति। आश्चर्यं। कथं वयं साध्यः? किमर्थं न? सर्वं साध्यम्। कथं कल्पितामः? वयं भारतीयाः ऋतुनुसारम् आहारपद्धतिः अस्ति। काश्मीरतः कन्याकुमारीपर्यन्तम् आहारवैशिष्ट्यम् अस्ति। तदेव स्वदेशी आहारं कथयन्ति। सत्यं, भारतीय आहारपद्धतिः बहु सुन्दरम् अस्ति। आं छात्राः इदानीं दृष्टुं किल यथा नानाविधधर्माणि सन्ति तथैव नानाविधभोजनमपि सन्ति। आगच्छन्तु, वयं सर्वे भोजनं कुर्मः। भोजनं सिद्धं वा? आम्, आगच्छन्तु भोजनं कुर्मः। माताजी, स्वादिष्टकर भोजनम् इदम्। आहा, अब्बा, मधुरं मधुरम्। माताजी, मधुरं मधुरम्। आहा, पोळिका, अन्नं, रसं, पायसं सर्वं स्वादिष्टम्। अब्बा, आहा, आं रुचिकरभोजनम्। आस्वादयतु, आस्वादयतु। अन्नदाता सुखी भव। अस्तु प्रियछात्र, सर्वे दृष्टं किल? स्वभोजनेन किं किम् उपयोगः
सर्वे स्वदेशीभोजनमेव खादन्ति तेन आरोग्यः स्वस्थं भवति वयं सर्वे शतं जीवामः शुभं भूयात्